channel. चंद्रयान तृतीयस्य परिभ्रमणशील परिज्ञानं चंद्रतले स्वकार्यम् अपूरयत् तद्धि सुरक्षितस्थाने संस्थाप्य निश्चेष्टरूपेण व्यवस्थापितम्। G20 शिखर सम्मेलनस्य चतुर्थस्य शेर्पा समुपवेशनस्य अद्य भविष्यति शुभारम्भः। उपवेशने विभिन्नदेशानां राष्ट्रियमण्डलाध्यक्षाः उपस्थास्यन्ति। देहल्याम् अद्यापि G20 शिखर सम्मेलनाय संपूर्ण वेशपूरितो भविष्यति अभ्यासः। ओडिशायाम् अतिवृष्टिप्रकोपः। 6 जनपदेषु विद्युत्पातेन प्रायः 10 जनाः दिवङ्गताः, 3 व्रणिताः। इस्राएल देशे न्यायिक परिवर्तनमालक्ष्य विरोध प्रदर्शनं सततं 35तमे सप्ताहे अपि सहस्राधिकसंख्यायाम् एकत्रिताः प्रशासन विरोधी प्रदर्शनकारिणः। एशिया चषक स्पर्धायां वर्षाभिरनिर्णीतं भारत पाकिस्तान द्वन्द्वम् उभाभ्यां दलाभ्यां लब्धः एकैकोऽङ्कः। अथापि द्वितीयस्यां क्रीडायां भारतेन पाकिस्तानं पराजित्य जितः हॉकी पंच एशिया चषकः। अनेन जयेन भारतेन 24तमे भविष्यमाणाय विश्वचषकाय अपि स्थानं प्राप्तम्। अभिवादे अयमहमस्मि तेजप्रकाशः। अत्र भवतां प्रियप्रेक्षकाणां हार्दिकम् अभिनन्दनम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ इदानीं वार्ताः विशदय्य। चन्द्रयान तृतीयस्य परिभ्रमणशील परिज्ञानं प्रज्ञानं चन्द्रतले स्वकार्यम् अपूरयत् तद्धि सुरक्षितस्थाने संस्थाप्य निश्चेष्टरूपेण व्यवस्थितमस्ति। अनेन सहैव APXS LIBC BS पेलोड इत्यपि निरुद्धे, याभ्यां डेटा लैंडर इति माध्यमेन पृथिव्यां प्रेष्यते। अवधेयं यत् तस्मिन् यन्त्रे ऊर्जा पूर्णतः अस्ति। यद्यपि सौरोर्जाग्राहकम् एतद्वर्षस्य सितम्बर मासस्य 22तमे दिनाङ्के अपेक्षिते अग्रिमसूर्योदये प्रकाशमवाप्तुम् उन्मुखम् अस्ति। रिसीवर इत्येतत् प्रापकम् अर्धमेव स्थितमस्ति। चन्द्रयान तृतीयस्य परिभ्रमणशील प्रज्ञानेन चन्द्रतले 100 मीटर मिता यात्रा कृता। भारतीयान्तरिक्षानुसन्धान संघटनेन ह्यः सतीश धवनान्तरिक्ष केन्द्रात् श्रीहरिकोटातः PSLV-C 57 इत्येतस्य माध्यमेन आदित्य L प्रथम इत्याख्यस्य उपग्रहस्य सफलतापूर्वकं प्रक्षेपणं कृतम्। अनेन सहैव भारतेन सूर्यस्य अध्ययनपरम् अभियानं प्रति अग्रिमम् एकं पदं वर्धितम्। आदित्य L प्रथम इत्येतत् 4 मासानां कालखण्डे L प्रथम इति बिन्दुं प्राप्स्यति, यत्र सूर्यस्य पृथिव्याश्च गुरुत्वाकर्षणबले आकर्षणस्य प्रतिकर्षणस्य च वर्धितानि क्षेत्राणि उत्पादयतः। आदित्य L प्रथम इत्यस्य सौराभियानस्य उद्देश्यं तावत् सौरवायोः सौरवायुमण्डलस्य च अध्ययनमस्ति। तत्रत्य तापन प्रकृतिम् अवगन्तुम् एतद् अभियानं साहाय्यं करिष्यति इति ध्येयम्। आदित्य प्रथम इत्यस्य वाहकः PSLV XL इति तादृशः प्रकारः अस्ति, यत्र अधिकमात्रायाम् इन्धनप्रापणाय दीर्घतरपट्टिकायुक्तानि यन्त्राणि सन्ति। भारतस्य प्रथमायाः अन्तरिक्ष खगोलविज्ञानवेधशालायाः एस्ट्रोसैट् इत्यस्याः प्रक्षेपणार्थमपि PSLV XL इत्येतस्य प्रकारस्य उपयोगः 15-द्विसहस्रतमे वर्षे सेप्टेम्बर मासस्य 28 दिनाङ्के जातः। ISRO इत्येतस्य अध्यक्षः S सोमनाथः सफलप्रक्षेपणानन्तरं सर्वान् वर्धाप्य कमिव L प्रथम इत्याख्यं केन्द्रं यावत् गत्वा सौराभियानम् एतद् विशेषतः सक्रियं स्यात् इति संसूचितम्।
Aditya L1 spacecraft has been injected in an elliptical orbit of 235 by 19,500 kilometers, which is intended very precisely by the PSLV, very unique mission mode here, with the upper stage of the PSLV taking 2 burn sequence for injecting the primary satellite for the first time. So I want to congratulate PSLV for such a very different mission approach today to do this mission of Aditya L1 to put it in the right orbit. Now, from now, the Aditya L1 will take its journey after some Earth maneuvers. It will start its journey to the L1 point. आदित्य एल प्रथम इत्याख्यस्य उपग्रहस्य सफलप्रक्षेपणानन्तरं राष्ट्रपतेः प्रधानमन्त्रिणः अन्येषां च वर्धापनसन्देशाः सर्वत्र प्रसारिताः। तावत् केन्द्रीयमन्त्री जितेन्द्र सिंहोऽपि विज्ञानगताम् उपलब्धिम् एतामुद्दिश्य सर्वे देशवासिनः वर्धापिताः। तेनोक्तं यत् एषः प्रक्षेपणपरः सफलः परिणामः अस्मदीयवैज्ञानिकानाम् अहर्निशश्रमस्य प्रतीकभूतः इति। तेनोक्तं यद् विज्ञानेन संयुक्ताः अन्याः अपि काश्चन संस्थाः सर्वसम्भवप्रकारेण अत्र शाल्ये स्वीः योगः प्रदत्तः इति ध्रुवम्। Indian scientists had been working, toiling day and night for years and years together, but now comes the moment of vindication, the moment of redeeming the pledge to the nation. And coming close on the heels of successful Chandrayaan-3 landing, the successful launch of Aditya L1 is also a testimony to the whole of science and a whole of nation approach which we have sought to adopt in our work culture. While ISRO is credited in executing this mission, the science institutes across the country have come forward to contribute in one form or the other, in small measure or big, to this mission. हरियाणा स्थिते नूह इत्यत्र G20 शिखरसम्मेलनस्य चतुर्थस्य अन्तिमस्य च शेर्पा समुपवेशनस्य अद्य शुभारम्भो भविष्यति। एतदुपवेशने एतच्छिखरसम्मेलनस्य आमन्त्रितानां सदस्यदेशानां राष्ट्रीयमण्डलाध्यक्षाः शेर्पा वरिष्ठप्रतिनिधयश्च उपस्थास्यन्ति। सर्वे प्रतिनिधयः देहल्याम् आयोक्ष्यमाणाय G20 समुपवेशनाय अन्तिमचर्चानां सज्जाः करिष्यन्ते। सितम्बर मासे 5 दिनाङ्के राज्यस्य समृद्धपरम्पराभिः संस्कृतिभिश्च ओतप्रोत सांस्कृतिककार्यक्रमाः प्रस्तोष्यन्ते। राष्ट्रीयराजधान्यां देहल्यां G20 समूहशिखरसम्मेलनम् उद्दिश्य सज्जताः अन्तिमचरणे सन्ति। अन्तिमचरणात्मिकीं सज्जतां निरीक्षितुम् अद्यापि देहल्यां विशिष्टातिथीनां यानानां सुरक्षापुरस्सरं सुचारुतया च गमनागमनं सुनिश्चेतुं पूर्वाभ्यासः करिष्यति। अत्रान्तरे देहल्यां स्थिताः अनेके मार्गाः परिवर्तयिष्यन्ते। चरणत्रये अयम् अभ्यासः करिष्यते। पूर्वाभ्यासस्य समयः अद्य प्रातः 8 वादनात् 9 वादनं यावत्, पुनश्च 9:30 वादनात् 10:30 वादनं नियतः। तथैव पुनः अन्तिमचरणे मध्याह्नोत्तर 12:30 वादनात् सायं 4:00 वादनं यावत् अस्ति। अत्र सन्दर्भे यातायातरक्षिबलेन परामर्शः प्रकाशितः अस्ति यत् दिनद्वयं यावत् अधिकाधिकजनाः मेट्रो रेल यानस्य प्रयोगं कुर्वन्त्विति, येन असौविध्यं न स्यात्। केन्द्रप्रशासनेन राष्ट्रमेकं निर्वाचनमेकम् इत्युद्दिश्य 8 सदस्यानाम् उच्चस्तरीयसमितेः सङ्घटनं कृतं। सहैव समितिसदस्यानां नामान्यपि उद्घोषितानि। राष्ट्रपतिचरः रामनाथ कोविन्दः समितेः अध्यक्षत्वेन चितः अस्ति। गृहमन्त्री अमितशाहः, कांग्रेस सांसदः अधीर रञ्जनः, राज्यसभायां विपक्षस्य भूतपूर्वनेता गुलाम नबी आजादः, NK सिंहः, सुभाष कश्यपः, हरीश साल्वे, संजय कोठारी च समितिसदस्याः नियुक्ताः। केन्द्रीयविधिन्यायमन्त्री अर्जुन राम मेघवालोऽपि समितिसमुपवेशनेषु विशेषतः आमन्त्रितसदस्यत्वेन उपस्थितो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी 20तमे आसियान भारत सम्मेलनस्य 18 च पूर्व एशिया सम्मेलने प्रतिभागग्रहणाय सितम्बर मासस्य 6 दिनाङ्के 2 दिवसयोः इण्डोनेशिया यात्रां गन्ता। उभयोः सम्मेलनयोः आतिथ्यं वर्तमानोऽध्यक्षः इण्डोनेशिया जकार्ता इत्यत्र करिष्यति। विगतवर्षे भारत आसियान सम्बन्धान् व्यापकरणनीतिकसन्धिस्तरं प्रापणान्ते एतदाद्यं सम्मेलनं भवति। एतस्मिन् भारत आसियान सम्बन्ध प्रगतिसमीक्षा करिष्यते। पारस्परिकसहयोगस्य आगामिनी दिशा अपि अत्र निर्धारयिष्यते।
अतः पृथक् पूर्वैशिया सम्मेलनम् आसियान देशानां नेतृभ्यः अवसरं प्रापयिष्यति। भारतं समेत्य एतस्य 8 संवादप्रतिभागिनः क्षेत्रीय वैश्विक महत्वप्रकरणे विचारविनिमयं करिष्यन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मु सितंबर मासस्य 5 दिनांके राष्ट्रीय शिक्षक दिवसावसरे नवदेहलीस्थिते विज्ञान भवने 75 चयनित शिक्षकेभ्यः एतद्वर्षीयान् राष्ट्रीय पुरस्कारान् प्रदाता। एतत् पुरस्कारोद्देश्यं देशस्य शिक्षकानाम् अद्वितीयस्य योगदानस्य रेखाङ्कनेन विहित अस्ति। पुरस्कार विजेतॄणां प्रधानमन्त्रिणा संवादाय अपि अवसरः लभेत। प्रधानमंत्री मोदी शिक्षक समारोहात् प्राक् एकं दृश्य श्रव्यं सन्देशपटलमाध्यमेन प्रसारयन् प्राह यदयं शिक्षायाम् उत्कृष्टतायाः प्रेरकोत्सवो भविता। अथ खेलवार्तासु एशिया चषक क्रिकेट स्पर्धायां भारत पाकिस्तानयोर्द्वन्द्वं श्रीलङ्कायाः कैण्डी क्रीडाङ्गणे वृष्टिकारणात् निरस्तम् अभवत्, अनिर्णीतम्। भारतीय दलस्य क्रीडनान्ते महती वृष्टिरभवत्, तस्मात् पाकिस्तान दलपक्षतः कन्दुकप्रक्षेपणम् एव न अभवत्। निर्णायकाः चिरं प्रतीक्षमाणाः उभाभ्यां दलनेतृभ्याम् आलापं कृत्वा क्रीडां निरस्तां कृतवन्तः। अस्यां स्थितौ उभाभ्यां दलाभ्याम् एकैकेन अङ्केन सन्तोषः करणीयो अभवत्। अस्मात् प्राक् भारतीय दलनायको रोहित शर्मा पणं विजित्य पूर्वं क्रीडनाय निर्णयम् अनैषीत्। भारतदलेन 50 कन्दुकक्षेपचक्रीया अपि क्रीडा न क्रीडिता। दलेन 49 पञ्चकन्दुकेषु मात्रं 66-200 धावनाङ्काः समर्जने शक्तम् अभवत्। एतस्मै लक्ष्याय हार्दिक पाण्ड्या ईशान किशनयोः युगलेन 38-100 धावनाङ्कानां महान् सहयोगः कृतः। प्रियाननाः सुहृदः, प्रवाही संवाद गीतादि संवलितः संस्कृत पात्रिका कार्यक्रमः वार्तावली इति ह्यः सायं 6:30 प्रसारितोऽपि सन् प्रसारणकाङ्क्षया सर्वेषां पुरतो भविष्यति। अथेदानीं भवन्तः एतत् कार्यक्रमान्त एव प्रातः 7:30 पुनस्सारितम् अवलोकयितुं सन्नद्धाः सन्तु इति। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावद् मङ्गलं भूयात्।